नमो नमः। सप्तमी कक्षायाः रुचिरा इति पाठ्यपुस्तके विद्यमानं सङ्कल्पः सिद्धिदायकः इति पाठं पठन्तः स्मः। तत्र एतावता अस्माभिः पाठविवरणे पार्वत्या तपः आचर्यमाणः अस्ति। तस्याः कठिनतपस्यां दृष्ट्वा तस्याः सखी प्रिया सखी बहु चिन्ताकुला, यतः पार्वती अपर्णा इति नाम्ना प्रसिद्धा। तया पञ्चाग्निव्रतम् आचरितम्, अथापि शिवः तस्याः व्रतेन न सन्तुष्टः, तपसा न सन्तुष्टः। तस्याः कृते वरम् अर्थात् दर्शनं न दत्तवान् इति विजया दृष्टवती। अतः विजया बहु चिन्तिता। विजयां चिन्तितां दृष्ट्वा पार्वती वदति, अयि आतुरहृदये, कथं त्वं चिन्तिता? परन्तु तपसः फलं तु कुत्रापि न दृश्यते। तस्मात् यतः सखी कुतः चिन्तिता, यतः तपसः फलं न दृश्यते। अतः पार्वत्याः सखी विजया व्याकुला अभवत्। भवती किमर्थं चिन्तिता अस्ति? एवं पार्वती स्वसखीं विजयाम् आश्वासयन्ती आसीत्। नेपथ्ये, अयि भोः, अहम् आश्रमवटुः, जलं वाञ्छामि। नेपथ्ये अर्थात् इयं कथा नाटकरूपेण अत्र प्रदर्शिता, अतः तदनुसारेण नेपथ्ये इत्युक्तम्, अर्थात् वेदिकायाः पृष्ठभागे इत्यर्थः। अर्थात् अभिनयमञ्चस्य पृष्ठतः निर्मितः प्रकोष्ठः इत्यर्थः। नेपथ्ये कः भवति? नेपथ्ये आश्रमवटुः भवति। आश्रमवटुः नाम आश्रमस्य ब्रह्मचारी, अर्थात् कश्चन तत्र पठति बालकः, सः इत्यर्थः। आश्रमे पठति यः बालकः, सः ब्रह्मचारी आश्रमवटुः इति कथ्यते। सः किं वाञ्छति? सः जलं वाञ्छति इच्छति इत्यर्थः। पार्वती विजययोः मध्ये वार्ता जायमाना आसीत्। सहसा एकः ब्रह्मचारी तत्र समागत्य जलं याचते। सः कः अस्ति? सः कुतः समागतः इति पार्वती विजया च न जानीतः। ससम्भ्रमं, विजये, पश्य, कोऽपि वटुः आगतोऽस्ति। ससम्भ्रमं, सम्भ्रमसहितं, वेगेन उत्साहेन इत्यर्थः। यदा कोऽपि गृहमागच्छति तदा सम्भ्रमः भवति। किं करणीयम्, अस्य स्वागतं कथं करणीयम् इति भावना आगच्छति। सा स्थितिः एव अत्र ससम्भ्रमम् इति पदेन उक्तम् अस्ति। विजये इति सम्बोधनपदं। हे विजये, पश्य, तत्र कश्चित् ब्रह्मचारी आगतवान् अस्ति। जलासनादिदानेन यथोचितं सम्माननं करोतु इति पार्वती विजयां सूचयति। विजया झटिति अगच्छत्। सहसैव वटुरूपधारी शिवः तत्र प्राविशत्। विजया कथम् अगच्छत्? झटिति अगच्छत्। झटिति अर्थात् शीघ्रतया, सहसैव, सहसा एव, अर्थात् अनुक्षणम् इत्यर्थः। अगच्छत् नाम गतवती इत्यर्थः। सहसैव कः तत्र प्राविशत्? सहसैव वटुरूपधारी शिवः तत्र प्राविशत्। वाक्यार्थः, यदा विजया द्वारसमीपं गता तदा एव शिवः ब्रह्मचारीवेषेण प्रवेशं कृतवान् इत्यर्थः। विजया, वटो, स्वागतं ते, उपविशतु भवान्। इयं मे सखी पार्वती, शिवं प्राप्तुम् अत्र तपः करोति।
ते तव कृते तुभ्यं युष्मत् इति शब्दः तस्य चतुर्थी विभक्तिः एकवचनं तुभ्यं ते इति रूपद्वयम्। विजया कस्य स्वागतं करोति? विजया वटोः ब्रह्मचारिणः स्वागतं करोति। वटोः स्वागतानन्तरं पार्वत्याः परिचयं कारयति। वटु इति शब्दः उकारान्तः पुल्लिङ्गः। सम्बोधनरूपं वटो वटु हे वटो हे वटु हे वटवः इति। विजया वदति, एषा मम सखी पार्वती अस्ति। एषा अत्र शिवं पतिरूपेण प्राप्तं तपस्यां करोति इति तं वटुं वदति। वटुः, हे तपस्विनी, किं क्रियार्थं पूजोपकरणं वर्तते? स्नानार्थं जलं सुलभं, भोजनार्थं फलं वर्तते। पार्वती तपः कर्तुम् आगता अस्ति। तपस्विनी इति सम्बोधनं। क्रियार्थं पूजाकार्यार्थम्। अस्याः कार्यं सन्ध्यावन्दनं, देवपूजा, हवनम् इत्यादि। ब्रह्मचारी वटुः, अत्र तपोपयुक्तानि साधनानि भवती सरलतया प्राप्नोति किं? किं पूजोपकरणं वर्तते? पूजोपकरणम् अर्थात् पूजायै अपेक्षितं साधनं, यथा जलं, समिधा, कुशम् इत्यादि पूजायै उपयुक्तानि साधनानि भवन्ति। स्नानार्थं जलं सुखपूर्वकं प्राप्यते वा न वा? भोजनार्थं फलम् अत्र आश्रमे वर्तते। सः वटुः वदति, पृच्छति च, क्योंकि जो वटु है वह शिव है। तो शिव जी पार्वती जी की तपस्या की परीक्षा के लिए उनसे पूछते हैं कि तुम यहाँ पे जो तपस्या कर रही हो, इसमें इस तपस्या में जिन जिन साधनों की आवश्यकता है, जैसे कि अगर हवन करना है तो उसकी सामग्रियाँ, स्नान करने के लिए जल इत्यादि सब यहाँ पर सुलभता से प्राप्त होते हैं, या तो हमें उनकी प्राप्ति के लिए भी परिश्रम करना पड़ता है इत्यादि। हे तपस्विनी इति पदेन वटुः कां संबोधयति? हे तपस्विनी इति पदेन वटुः पार्वतीं संबोधयति। एवं वटुः तपोपयुक्तसाधनानां प्राप्तिविषये प्रश्नान् करोति पार्वत्याः निकटे। त्वं तु जानासि एव शरीरमाद्यं खलु धर्मसाधनम् इति वटुः पार्वतीं वदति। शरीरमाद्यं, शरीरम् आद्यम् इति पदद्वयं। शरीरम् अर्थात् देहः इत्यर्थः। आद्यं प्रथमं, प्रमुखं, मुख्यम् इत्यर्थः। धर्मसाधनं धर्मकार्याय माध्यमं, धर्म के लिए साधन इत्यर्थः। गमनार्थं प्रमुखं साधनम् अस्ति यानं। लेखनार्थं प्रमुखं साधनम् अस्ति लेखनी। जप हवन पूजनादिविधि धर्मकार्यार्थं प्रमुखं साधनम् अस्ति शरीरं। शरीरं प्रथमम् आद्यं धर्मसाधनम् अस्ति। अर्थात अगर हमें अपने घर से स्कूल विद्यालय जाना है तो वहाँ जाने के लिए हमें वाहन की आवश्यकता है, जैसे कि बस है, कार है इत्यादि। और अगर हमें लिखना है तो लिखने के लिए पुस्तक और लेखनी, इन दोनों की आवश्यकता जैसे होती है, उसी प्रकार से पूजन आदि कार्य करने के लिए शरीर की बहुत ज़्यादा आवश्यकता होती है। प्रमुख रूप से शरीर की आवश्यकता होती है। इसीलिए कहा कि शरीर माध्यम खलु धर्म साधनम। यद्यपि लेखन पठन आदि के लिए भी शरीर का होना आवश्यक है, लेकिन फिर भी यहाँ पर धर्म साधन अर्थात भगवान की प्राप्ति के मार्ग में सबसे प्रमुख शरीर है, यह कहते हैं। शरीरस्य पोषणं तु आवश्यकमस्ति। प्रतिदिनम् आहारस्य आवश्यकता भवति। आहारेण एव शरीरे शक्तिः भवति। शक्त्या वयं सर्वविधं कार्यं कर्तुं शक्नुमः। अत्र भवती तपः कर्तुं समागता अस्ति। अतः भवत्याः अर्थात् पार्वत्याः
तपस्सहायकानि धर्मकार्याणि कर्तुम् अपि शरीरस्य पोषणम् आवश्यकम्। अतः शरीरम् एव धर्मस्य आद्यं साधनम् अस्ति इति वटुः वदति। पार्वती तूष्णीं तिष्ठति। वटोः कथनं श्रुत्वापि पार्वती तूष्णीं तिष्ठति। तूष्णीं नाम मौनम् इत्यर्थः। पार्वती वटवे किमपि उत्तरं न ददाति। वटुः: हे तपस्विने, किमर्थं तपः तपसि शिवाय? तत्र पुनः वटुः पार्वतीं पृच्छति, किं शिवस्य प्राप्त्यर्थं त्वं तपः आचरसि इति। हे तपस्विनी, भवती किन्निमित्तं तपः आचरति? किं भवत्याः तपसः प्रयोजनं शिवप्राप्तिः अस्ति वा इति। पार्वती वटोः इदं वाक्यं श्रुत्वापि तूष्णीं भवति। पार्वत्याः आश्रमे आगतः वटुः प्रथमं पार्वत्यै तपः कर्तुम् अपेक्षितं साधनं प्राप्यते वा न वा इति प्रथमं प्रश्नं करोति। पार्वत्याः फलाहारविषये पृच्छति। तदा पार्वती मौनं तिष्ठति। तदनन्तरं तपसः कारणं किम् इति प्रश्नं करोति। पुनः शिवप्राप्तये तपः करोति वा इति प्रश्नं करोति। तदापि पार्वती तूष्णीं तिष्ठति। विजया आकुलीभूय आम् तस्मै एव तपः तपते। विजया कथं वदति? आकुलीभूय अर्थात व्याकुलीभूय, व्याकुल होकर इत्यर्थः। विजया आकुलीभूय किं वदति? सा वदति आम् तस्मै एव तपः तपति इति। तस्मै अर्थात शिवस्य निमित्तम् इत्यर्थः। पार्वती शिवस्य कृते एव तपस्यां करोति इति। वटुरूपधारी शिवः सहसैव उच्चैः उपहसति। वटुरूपधारी वास्तविकं ब्रह्मचारी न, अपि तु शिवः एव वटुरूपेण आगतः आसीत्। सः पार्वत्याः शक्तिं परीक्षते स्म। शिवप्राप्त्यर्थं तपः करोति इति श्रुत्वा सः उपहसति। वटुः कथम् उपहसति? उच्चैः उपहसति। वटुः कदा उपहसति? सहसैव उपहसति, सहसैव झटिति। अयि पार्वती, सत्यमेव त्वं पतिम् इच्छसि? उपहसन् नाम्ना शिवः अन्यथा अशिवः श्मशाने वसति। वटुः पार्वतीं किं पृच्छति? किं भवती सत्यमपि शिवं पतिरूपेण वाञ्छति इति। पार्वती इति ईकारान्तः स्त्रीलिङ्गशब्दः, तस्य सम्बोधनरूपं पार्वती इति। सत्यमेव, सत्यम् एव इति रूपद्वयम्। इच्छसि इति क्रियापदम्। अत्र इषु धातोः लट्लकाररूपाणि एवं भवन्ति। इच्छति, इच्छतः, इच्छन्ति, इच्छसि, इच्छथः, इच्छथ, इच्छामि, इच्छावः, इच्छामः। मध्यमपुरुष एकवचनरूपम् इच्छसि इति। वटुः उपहसन् किं वदति? नाम्ना शिवः अन्यथा अशिवः श्मशाने वसति इत्यादि। शिवः अर्थात् मङ्गलः, अशिवः अमङ्गलः। श्मशाने चिताभस्म अस्थीनि च भवन्ति। एतानि अमङ्गलसूचकानि भवन्ति। एतेषां साकं यः वसति सः अपि अमङ्गलः भवति। अतः शिवस्य नाम यद्यपि शिवः इति अस्ति, तथापि सः अशिवः अर्थात् अमङ्गलः अस्ति इति वदति। यस्य त्रीणि नेत्राणि, वसनं व्याघ्रचर्म, अङ्गरागः चिताभस्म, परिजनाश्च भूतगणाः, किं तमेव शिवं पतिमिच्छसि? शिवस्य कति नेत्राणि? त्रीणि नेत्राणि। वसनम् अर्थात् वस्त्रं। किं तस्य वसनं? व्याघ्रचर्म। अङ्गरागः किं? चिताभस्म। अङ्गरागः प्रसाधनं। चिताभस्म शवदाहनानन्तरं लभ्यमानं भस्म इत्यर्थः। शिवस्य परिजनाः के? भूतगणाः। परिजनः इत्युक्ते सम्बन्धी, बन्धुगण, बान्धवाः इत्यर्थः। सामान्यजनानां द्वे नेत्रे भवतः, परन्तु शिवस्य त्रीणि नेत्राणि सन्ति इति प्रथमः। सामान्यजनाः कार्पासस्य और्णस्य वा वस्त्रं धरन्ति, परन्तु शिवस्य वस्त्रं तु व्याघ्रचर्म अस्ति। सामान्यतः चन्दनं, हरिद्रा इत्यादयः अङ्गरागाः भवन्ति,
परन्तु शिवस्य अङ्गरागः चितायाः भस्म अस्ति। शिवस्य परिवारजनाः भूतगणाः सन्ति। एवं वटुः शिवस्य विषये बहु किमपि वदति। किं भवती तादृशं शिवं पतिरूपेण इच्छति इति पार्वतीं पृच्छति। पार्वती क्रुद्धा सती, अरे वाचाल, अपसर, जगति न कोऽपि शिवस्य यथार्थं स्वरूपं जानाति। यथा त्वम् असि तथैव वदसि। पार्वती कथं वदति? क्रुद्धा सती वदति, अर्थात् कुपिता सती। वाचाल इति सम्बोधनपदं कस्य कृते? वटोः कृते। वाचालः नाम बहुभाषी। अपसर, अपगच्छ इति वदति। जगति कोऽपि किन्न जानाति, किन्न जानाति, शिवस्य यथार्थं रूपं न जानाति। पार्वती वटोः वचनात् क्रुद्धा भवति। सा आवेगेन वदति, अरे वाचाल, इतः अपगच्छ। अस्मिन् संसारे कोऽपि जनः शिवस्य वास्तविकं रूपं न जानाति। त्वं यथा असि तथैव शिवस्य विषये अपि वदसि। विजयां प्रति, सखी चल, यः निन्दां करोति सः पापभाग् भवति एव, यः शृणोति सोऽपि पापभाग् भवति इति। सखी सम्बोधनरूपं। यः निन्दां करोति सः तु पापभाग् भवत्येव, अर्थात पापस्य भाजनम, पापस्य भागी, पाप का भागी इत्यर्थः। पार्वती कहती है कि जो निंदा करता है वह तो पापी होता है, अर्थात उसको तो पाप भोगना ही है, लेकिन उस निंदा को जो सुनता है वह भी पाप का भागी होता है, इसलिए यहाँ से चलो। पार्वती विजयां प्रति वदति, हे सखी, इतः चल। यः जनः अपरस्य निन्दां करोति सः पापे सहभागी भवति, परन्तु यः कोऽपि निन्दावार्तायाः श्रवणं करोति सः अपि पापस्य भोक्ता भवति। अहं शिवस्य निन्दां श्रोतुं न इच्छामि, अहं पापं कर्तुं न इच्छामि, अतः आवाम् अन्यत्र गच्छाव। पार्वती द्रुतगत्या निष्क्रामति, द्रुतगत्या शीघ्रतया निष्क्रामति, निर्गच्छति इत्यर्थः। तदैव पृष्ठतः वटोः रूपं परित्यज्य शिवः तस्याः हस्तं गृह्णाति। वटोः रूपं परित्यज्य कः त्यजति? वटोः रूपं शिवः। पार्वत्याः हस्तं कः गृह्णाति? शिवः गृह्णाति। वस्तुतः सः वटुः शिवः एव आसीत्। सः पार्वत्याः मनोभावं ज्ञातुं तत्र वटुः भूत्वा समागतः। अधुना पार्वत्याः शिवविषये अनन्यां भक्तिं दृष्ट्वा प्रसन्नः भवति। अतः वटुरूपं त्यक्त्वा शिवरूपं धृत्वा पार्वत्याः हस्तं गृह्णाति, तां पत्नीरूपेण स्वीकरोति। पार्वती लज्जया कम्पते। का लज्जया कम्पते? पार्वती लज्जया कम्पते, अर्थात् पार्वती शिवं दृष्ट्वा लज्जाम् अनुभवति। पार्वती स्वस्य प्रियकरं दृष्टवती। प्रियकरः तस्याः हस्तं गृहीतवान् अस्ति, अतः तस्याः लज्जा भवति। केन तस्याः शरीरे कम्पनं भवति? शिवः पार्वत्याः हस्तं गृहीतवान् इत्यस्मात् पार्वत्याः कम्पनं भवति। कम्पनम् इति कम्पते, तत्र कम्प् इति धातोः आत्मनेपदरूपं कम्पते इति लट्लकारस्य रूपं। कम्पते, कम्पेते, कम्पन्ते, कम्पसे, कम्पेथे, कम्पध्वे, कम्पे, कम्पावहे, कम्पामहे इति रूपं भवति। शिवः पार्वती, प्रीतोऽस्मि तव संकल्पेन, अद्य प्रभृति अहं तव तपोभिः क्रीतदासोऽस्मि। शिवः किं वदति? प्रीतोऽस्मि तव संकल्पेन, अद्य प्रभृति अहं तव तपोभिः क्रीतदासोऽस्मि। अहं भवत्याः प्रतिज्ञया प्रसन्नः अस्मि। अद्य आरभ्य अहं शिवः तव तपस्यया क्रीतः दासः अभवम्। प्रीतोऽस्मि, प्रीतः अस्मि, प्रीतः सन्तुष्टः इत्यर्थः। अस्मि, अस् इति धातोः उत्तमपुरुषस्य एकवचनरूपं
अस्मि इति सङ्कल्पेन सत्प्रयासेन सदिच्छया अद्य प्रभृति अस्मात् दिनात् आरभ्य अद्यारभ्य इत्यर्थः। तपोभिः तपस्याभिः तपस् इति सकारान्तः शब्दः तपः तपसि तपांसि तपः तपसि तपांसि तपसा इति तृतीया विभक्तिः तपसा तपोभ्यां तपोभिः इति तृतीया विभक्त्याः बहुवचनरूपं। क्रीतदासोऽस्मि क्रीतदासः अस्मि क्रीतदासोऽस्मि क्रीतः खरीदा गया इत्यर्थः। दासः सेवकः। भवती तपोधनेन मां क्रीतवती इदानीम् अहं भवत्याः दासः अस्मि इति शिवः वदति। एवं पार्वती शिवस्य मनः जयति तस्याः इच्छापूर्तिः भवति। एषा कथा कुमारसम्भवम् इति काव्ये अस्ति। कुमारसम्भवं काव्यं कालिदासः रचितवान्। नीतिः कथायाः अन्ते कथा अस्मभ्यं किं ज्ञापयति इति उच्यते। दृढनिर्णयः आवश्यकः जीवने इति प्रथमा नीतिः। सङ्कल्पः आवश्यकः। यदि किञ्चित् प्राप्तव्यं तर्हि तत्र सङ्कल्पः आवश्यकः। लक्ष्यसाधनार्थं परिश्रमः करणीयः। परिश्रमसमये विचलनं मनसि चञ्चलता न भवेत्। परिश्रमेण सर्वं साधयितुं शक्यते। कठोरलक्ष्यसाधनार्थं कठोरश्रमः करणीयः। वयमपि विद्याप्राप्तिनिमित्तं ज्ञानार्जनार्थं च सङ्कल्पं कुर्मः। तदर्थं श्रद्धया पठनीयं परिश्रमः करणीयः। अधिकं पठनं लेखनं च करणीयं। तदा उत्तम अंकान् प्राप्नुमः। अर्थात अगर हम पढ़ाई में आगे बढ़ना चाहते हैं तो हमें अपने अंदर एक विश्वास लाना होगा। हमें अपने मन को दृढ़ बनाना होगा कि हम इस कार्य को कर सकते हैं। और जब तक हम अपने लक्ष्य को प्राप्त नहीं करते हैं हमें रास्ते से पीछे नहीं भागना है। ऐसा हमें अपने मन में दृढ़ निश्चय कर लेना है। यही कहानी हमें सिखाती है। धन्यवाद।